इंद्राय नमः। आत्मातीय समुद्भव कार्यदोषहन्त्रे नमः। ॐ राघवेन्द्राय नमः। सर्वप्रमत्त पदार्थे नमः। ॐ राघवेन्द्राय नमः। कालत्रया प्रार्थना कर्ते हि कमुस्वीक सर्वेष्ट पदार्थे नमः। ॐ राघवेन्द्राय नमः। आगम्य महिम्ने नमः। ॐ राघवेन्द्राय नमः। महायशसे नमः। ॐ राघवेन्द्राय नमः। श्रीमध्ववत दुर्गाब्धिचन्द्राय नमः। ॐ राघवेन्द्राय नमः। अनगाय नमः। ॐ राघवेन्द्राय नमः। शक्ति प्रदक्षिणकर्त सर्वयात्र फलदात्रे नमः। ॐ राघवेन्द्राय नमः। क्षीरोधारण सर्वतीर्थस्थान फलदातृ संवृन्दावन गतजलाय नमः। ॐ राघवेन्द्राय नमः। करुणा सर्वाभीष्टदात्रे नमः। ॐ राघवेन्द्राय नमः। कीर्तनेन वेद्यात्यर्थ ज्ञानदात्रे नमः। ॐ राघवेन्द्राय नमः। संसारमग्न गणोद्धारकर्ते नमः। ॐ राघवेन्द्राय नमः। इष्टादिरोग निवर्तकाय नमः। ॐ राघवेन्द्राय नमः। दिव्यदृष्टिदात्रे नमः। ॐ राघवेन्द्राय नमः। मूक वाक्पटि तत्त्वपदार्थे नमः। ॐ राघवेन्द्राय नमः। प्रदार्थे नमः। ॐ राघवेन्द्राय नमः। शक्तिदात्रे नमः। ॐ राघवेन्द्राय नमः। विगत सर्वदोषाग्ने नमः। ॐ राघवेन्द्राय नमः। मुखं च समीश नावयवदात्रे नमः। ॐ राघवेन्द्राय नमः। भूतप्रेत पिशाचादि पीडाग्ने नमः। ॐ राघवेन्द्राय नमः। संयोजना ज्ञानपुत्रदात्रे नमः। ॐ राघवेन्द्राय नमः। ज्ञानभक्तादिवर्धनाय नमः। ॐ राघवेन्द्राय नमः। इष्टदाय नमः। ॐ राघवेन्द्राय नमः। चौर महाव्यक्त सप्तनक्षादि पीडाग्ने नमः। ॐ राघवेन्द्राय नमः। स्तोत्र पठने स्तोत्र समृद्धिदाय नमः। ॐ राघवेन्द्राय नमः। यत् प्रद्योतनद्योत प्रतापाय नमः। ॐ राघवेन्द्राय नमः। कूर्मास्वरस्थिताय नमः। ॐ राघवेन्द्राय नमः। कद्योतनद्योत प्रतापाय नमः। ॐ राघवेन्द्राय नमः। श्रीराममानसाय नमः। ॐ राघवेन्द्राय नमः। कृताकाशाय वसनाय नमः। ॐ राघवेन्द्राय नमः। श्रीहारवक्षसे नमः। ॐ राघवेन्द्राय नमः। दण्डल विसण्डलु दण्ड कमण्डलु विराजिताय नमः। ॐ राघवेन्द्राय नमः। अभयज्ञान मुद्राक्षमाल शीलाकराम्बुजाय नमः। ॐ राघवेन्द्राय नमः। योगेन्द्र मध्यपादाब्जाय नमः। ॐ राघवेन्द्राय नमः। त्रिपाटनवज्राय नमः। ॐ राघवेन्द्राय नमः। सूरगणाधीशाय नमः। ॐ राघवेन्द्राय नमः। सेवालब्ध सर्वसम्पदे नमः। ॐ राघवेन्द्राय नमः। प्रदर्शकाय नमः। ॐ राघवेन्द्राय नमः। प्रदानकल्पद्रुमाय नमः। ॐ राघवेन्द्राय नमः। बोधकाय नमः। ॐ राघवेन्द्राय नमः। कृते नमः। ॐ राघवेन्द्राय नमः। बहुवादि विजयिने नमः। ॐ राघवेन्द्राय नमः। अन्यवर्धन पादाब्धिजेक जलसञ्चयाय नमः। ॐ राघवेन्द्राय नमः। सुनदीतुल्य सद्गुणाय नमः। ॐ राघवेन्द्राय नमः। भाग विध्वंसकर निजपूर्ति प्रदर्शकाय नमः। ॐ राघवेन्द्राय नमः। जगद्गुरुवे नमः। ॐ राघवेन्द्राय नमः। उपानिधिये नमः। ॐ राघवेन्द्राय नमः। सर्वशास्त्र विशारदाय नमः। ॐ राघवेन्द्राय नमः। सर्वेन्द्रिय दोषाग्ने नमः। ॐ राघवेन्द्राय नमः। अक्षर मनोदिताय नमः। ॐ राघवेन्द्राय नमः। सर्वसौख्यकृते नमः। ॐ राघवेन्द्राय नमः। तपोद प्राणदात्रे नमः। ॐ राघवेन्द्राय नमः। पुरुषो जीवने नमः। ॐ राघवेन्द्राय नमः। मालिकोद्धात्रे नमः। ॐ राघवेन्द्राय नमः। समग्र टीका व्याख्यार्थे नमः। ॐ राघवेन्द्र।